ब्रह्मवैवर्त पुराणम श्री कृष्ण जन्म खंड पंचमाध्याय राधा मंदिर षोडश द्वाराणां वर्णनम षोडश द्वाराते क्रमोत्तरम राधा यंतर गृहे देवानां गमनम राधा मंदिर वर्णनम देवै राधा मंदिरे श्री कृष्ण तेजस्वरूपस्य दर्शनम ब्रह्मेश धर्मकृतः श्री कृष्ण स्तव राजः तत्पठन फल कथनम च श्री नारायण उवाच गोलोकं निखिलं दृष्ट्वा देवास्ते हृष्टमानसाः पुनराजग्मो राधायाः प्रधानद्वारमेव च सद्रत्नमणिनिर्माणं वेदिकायुग्मसंयुतं हरिद्राकारमणिना वज्रसम्मिश्रितेन च अमूल्यरत्नरचित कपाटेन विभूषितं द्वारे नियुक्तं ददृशोर्वीरभानो मणुत्तमं रत्नसिंहासनस्थं च रत्नाभरणभूषितं श्वेतवस्त्रपरिधानं सद्रत्न मुकुटोज्ज्वलम् द्वारं चित्र विचित्रेण विचित्रं परमद्भुतं सर्वं निवेदनं चक्रोर् देवादौ वारिकं मुदा तानुवाच द्वारपालो निःशङ्कं त्रिदशेश्वरान् नाहं विनाज्ञया गन्तुं दातुं साम्प्रतमीश्वरः किङ्करान् प्रेषयामास श्रीकृष्णस्थानमेव च हरेरनुज्ञां सम्प्राप्य ददौ गन्तुं सुरान्मुने तं सम्भाष्य युयुर्देवा द्वितीयं द्वारमुत्तमम् ततोऽधिकं विचित्रं च सुन्दरं सुमनोहरं द्वारे नियुक्तं ददृशश्चन्द्रभानुं च नारद किशोरं श्यामलं चारु स्वर्णवित्रधरं वरं रत्नसिंहासनस्थं च रत्नभूषणभूषितं गोपानां च समूहेन पञ्चलक्षेण शोभितं तं सम्भाष्य ययुर्देवास्तृतीयं द्वारमुत्तमं ततोऽति सुन्दरं चित्रं ज्वलन्तं मणितेजसा द्वारे नियुक्तं ददृशुः सूर्यभानुं च नारद द्विभोजं मुरलीहस्तं किशोरं श्यामसुन्दरं मणिकुण्डलयुग्मेन कपोलस्थलराजितं रत्नदण्डकरं श्रेष्ठं प्रेष्यं राधेशयो परं नवलक्षेन गोपानां वेष्टितं च नृपेन्द्रवत् तं सम्भाष्य ययुर्देवाश्चतुर्थं द्वारमेव च तेभ्यो विलक्षणं रम्यं सुदीप्तं मणितेजसा
अत्यद्भुत विचित्रेण भूषितं सुमनोहरं द्वारे नियुक्तं ददुशोर् वसुभानुं ब्रजेश्वरम् केशोरं सुन्दरवरं मणिदण्डकरं परं रत्नसिंहासनस्थं च रत्नसिंहासनस्थं च रत्नभूषणभूषितं पक्वबिम्बाधरुष्टं च सस्मितं सुमनोहरम् तं सम्भाष्य ययुदेवा पञ्चमं द्वारमेव च वज्रभित्तिस्थितैश्चित्र विचित्रैर्ज्वलितं परं द्वारपालं च ददृशुर्देवभानुं च तत्र वै चारुसिंहासनस्थं च रत्नभूषणभूषितम् मयूरपि च चूडं च रत्नमालाभिभूषितम् कदम्बपुष्पसंसक्त सद्रत्नकुण्डलोज्ज्वलम् चन्दनागरुकस्तूरे कुङ्कुमद्रवचर्चितं नृपेन्द्रवरतुल्यं च दशलक्षप्रजान्वितं तं वेत्रपाणिं सम्भाष्य ययुर्देवामुदान्विताः विलक्षणं द्वारषट्कम् चित्रराजे विराजितं वज्रभित्ते युग्मयुक्ते पुष्पमाल्यविभूषिते द्वारे नियुक्तं ददृशुः शुक्रभानुं ब्रजेश्वरम् नानालङ्कारशोभाढ्यं दशलक्षप्रजान्वितम् श्रीकण्डपल्लवासक्त कपालं कुण्डलोज्ज्वलं तोरणं सुरास्तं सभाष्य ययोर्द्वारं च सप्तमं नानाप्रकारचित्रं च षड्भ्यश्चाति विलक्षणम् द्वारे नियुक्तं ददृशो रत्नभानुं हरे प्रियं चन्दनोक्षित सर्वाङ्गं पुष्पमालाभिभूषितं भूषितं भूषणैरम्यैर्मणिरत्नमनोहरैः गोपैर्द्वादशलक्षैश्च राजेन्द्रमिव राजितम् रत्नसिंहासनस्थं च स्मेरानन सरोरुहम् तं वेत्रहस्तं सम्भाष्य जग्मुर्देवेश्वरामुदा विचित्रमष्टमं द्वारं सप्तभ्योऽपि विलक्षणम् दौवारिकं ते ददृशुः सुपार्श्वं सुमनोहरं सस्मितं सुन्दरवरं श्रीकण्डतिलकोज्ज्वलं बन्धुजीवाधरुष्टं च रत्नकुण्डलमण्डितं सर्वालङ्कारशोभाढ्यम् रत्नदण्डधरं वरम् गोपैर्द्वादशलक्षैश्च किशोरैश्च समन्वितं ततः शीघ्रं ययुर्देवा नवमं द्वारमीप्सितम् वज्रसद्रत्नरचितं
चतुर्वेदिः समन्वितम् अपूर्वचित्ररचित मालजालैर्विराजितम् द्वारपालं च ददृशुः सुबलं ललिताकृतिं नानाभूषणशौभाढ्यं भूषणार्हं मनोहरम् वज्रैर्द्वादशलक्षैश्च संयुक्तं सुमनोहरम् तं दण्डहस्तं सम्भाष्य सुराद्वारातरं ययुः विशिष्टं दशमं द्वारं दृष्ट्वा ते विस्मयं ययुः सर्वानिर्वचनीयं चाप्यदृष्टमश्रुतं मुने ददृशर्द्वारपालं च सुधामानं च सुन्दरम् अनिवर्चनीयरूपं कृष्णतुल्यं मनोहरम् गोपविंशतिलक्षाणां समूहै परिवारितं तं दण्डहस्तं दृष्ट्वैव जग्मुर्द्वारान्तरं सुराः द्वारमेकादशाख्यं च सुचित्रं महदद्भुतं द्वारपालं च तत्रस्थं श्रीदामानं ब्रजेश्वरम् राधिकापुत्रतुल्यं च पीतवस्त्रेण भूषितम् अमूल्यरत्नरचित रत्नसिंहासनस्थितम् अमूल्यरत्नभूषाभिर्भूषितं सुमनोहरम् चन्दनागुरुकस्तूरीकुङ्कुमेन विराजितम् गण्डस्थलकपोलार्हसद्रत्नकुण्डलोज्ज्वलम् सद्रत्नश्रेष्ठरचितविचित्रमुकुटोज्ज्वलम् प्रफुल्लमालतिमाला जालैः सर्वाङ्गभूषितम् कोटिगोपैः परिवृतं राजेन्द्राधिकमुज्ज्वलम् तं सम्भाष्य ययुर्द्वारं द्वादशाख्यं सुरामुदा अमूल्यरत्नरचित वेदिकाभिसमन्वितम् सर्वेषां दुर्लभं चित्रम् अदृश्यमश्रुतं मुने वज्रभित्तिस्थितं चित्रं सुन्दरं सुमनोहरम् द्वारे नियुक्ता ददृशुर्देवा गोपाङ्गनावराः नवयौवनसम्पन्ना रत्नाभरणभूषिताः पतिवस्त्रपरिधानाः कभरे भारभूषिताः सङ्घधीमालतिमाला जालैः सर्वाङ्गभूषिताः रत्नकङ्कणकेयोररत्ननूपुरभूषिताः रत्नकुण्डलयुग्मेन गण्डस्थलविराजिताः चन्दनागुरुकस्तूरीकुङ्कुमद्रवचर्चिताः पीनश्रोणीभरानम्र नितम्बाभारपीडिताः गोपीनां शतकोटीनां श्रेष्ठा पृष्ठा हरेरपि गोपीश्च कोटिशो दृष्ट्वा सुरस्ते विस्मयं ययुः सम्भाष्यतामुदा युक्ता ययुर्द्वारातरं मुनिः
ततश्च क्रमशो विप्र त्रिषु द्वारेषु तत्र वै कोपाङ्गनानां सृष्टाश्च तदृशो सुमनोहराः वराणां च वररम्या धन्यमान्याश्च शोभनाः सर्वा सौभाग्ययुक्ताश्च राधिकाया प्रियाश्च ताः भूषिता भूषणैरम्यैः प्रोद्भिन्न नवयौवनाः एवं द्वारत्रयं दृष्ट्वा स्वप्नाज्ञानाद्भुतश्रुतम् अदृश्यमते रम्यं चाप्यनिरूप्यं विचक्षणैः तास्ता सम्भाष्य देवास्ते विस्मिता ययोरीश्वराः राधिकाभ्यन्तरं द्वारं षोडशाख्यं मनोहरम् सर्वासां च प्रधानं च गोप्यं गोपाङ्गनागणैः त्रयस्त्रिंशद्वयस्यानां निकरैर्वेष्टितं मुने तेषामणिर्वचनीयैर्नानागुणसमन्वितैः रूपयौवनसम्पन्नैरत्नालङ्कारभूषितैः रत्नकङ्कणकेयूररत्ननूपुरभूषितैः तद्रत्नकिङ्किणीजालैर्मध्यदेशविभूषितैः रत्नकुण्डलयुग्मेन गण्डस्थलविराजितैः प्रफुल्लमालतीमाला जालैर्वक्षस्थलोज्ज्वलैः शरत्पार्वण पद्मानां प्रभां मुह्यन्मुख्येन्दुभिः पारिजातप्रसूनानां माला जालेन वेष्टितैः पक्वबिम्बाधरोष्टैश्च स्मेरानधसरोरुहैः पक्वदाढिमद्बीजाभिः शोभितैर्दन्तपङ्क्तिभिः चारुचम्पकवर्णाभिर्मध्यस्थलकुशैर्मुणे गजमौक्तिकयुक्ताभिर् नासिकाभिर्विराजितैः खगेन्द्रचारोचञ्चूनां शोभामुष्णाभिरेव च गजेन्द्रगण्डकनिनां स्तनभारभराणतैः पीनश्रोणिभरार्तैश्च मुकुन्दपदमानसैः निमेषरहिता देवा द्वारं च ददृशुश्च ताः लसद्रमणीरत्नैश्च वेदिकायुग्मशोभितं हरिन्मणीनां स्तम्भानां समूहै संयुतं सदा सिन्दूरकारमणिभिर् मध्यस्थलविराजितैः पारिजातप्रसूनानां मालाजालैर्विभूषितम् तत्संस्पर्शैर्गन्धवाहैः सर्वत्र सुरभिकृतम् दृष्ट्वा तत्परमाश्चर्यम् अधिकाभ्यन्तरं सुराः श्रीकृष्णचरणाम्भोज दर्शनैकमनोरथाः तासम्भाष्य ययुशीघ्रं पुलकाञ्चित विग्रहाः भक्त्युद्रेकादश्रुपूर्णाः किञ्चिन्नम्रात्मकन्धराः
आराध्ये ददृशुर्देवार्हदिकाभ्यन्तरं वरम् मन्दिराणां च मध्यस्थं चतुःशालं मनोहरम् अमूल्यरत्नसाराणां सारेण रचितं परम् नानारत्नमणिस्तम्भैर्वज्रयुक्तैश्च भूषितम् पारिजात प्रसूनानां मालाजालैर्विराजितम् मुक्तासमूहैर्माणिक्यैः श्वेतचामरदर्पणैः अमूल्यरत्नसाराणां कलशैर्भूषितं मुनि पट्टसूत्र ग्रंथियुक्त श्रीकंड पल्लवान्वितैः मणिस्तंभ समूहैश्च रम्य प्रांगण भूषितं चंदना गुरु कस्तूरे कुंकुम द्रव संयुतं शुक्लधान्य शुक्लपुष्प प्रवाल फल तंडुलैः पर्णदूर्वाक्ष तैर्लाजैर् निर्मञ्चन विभूषितैः फलयुक्तैरत्नकुम्भैः सिन्दूरकुङ्कुमान्वितैः पारिजात प्रसूनानां मालायुक्तैर्विराजितं प्रसूनाक्तैर्गन्धवाहैः सर्वत्र सुरभिकृतम् सर्वानिर्वचनीयं च यद्द्रव्यमणिरूपितं ब्रह्माण्डे दुर्लभं यद्यत् वस्तुभिस्तैर्विराजितम् पारिजात प्रसूनानामालाजालै सुशोभितं रत्नशय्या सुललिताः सूक्ष्मवस्त्रपरिच्छदाः कोटिश रत्नकुम्भाश्च रत्नपात्राणि नारद अमूल्यानि च चारुणि तैस्तैरेव विभूषितम् नानाप्रकारवाद्यानां कलनादैर्निनादितम् स्वरयन्त्रैश्च वीणाभिर्गोपे सङ्गीत सुश्रुतम् मोहितं वाद्य शब्दैश्च मृदङ्गानां च नारद गोपानां कृष्णतुल्यानां समोहे परिवारितम् राधासखीनां गोपीनां वृन्दैर्वृन्दैर्विराजितम् राधा कृष्ण गुणोद्रेक पद संगीत सुश्रुतम् एवमभ्यन्तरं दृष्ट्वा बभूवुर्विस्मितासुराः सुश्रुवुर्मधुरं गीतं ददृशुर्नृत्यमुत्तमम् तत्र तस्तु सुरा सर्वे ध्यानैकतानमानसाः रत्नसिंहासनं रम्यं ददृशुस्त्रिदशेश्वराः धनुशतप्रमाणं च परितो वर्तुलकृतिम् सद्रत्न क्षुद्रकलश समूहैश्च समन्वितम् चित्रपुत्तलिका पुष्प चित्रकानन भूषितम् तत्र तेजः समूहं च सूर्यकोटे समप्रभम् प्रभया ज्वलितं ब्रह्मन्नाश्चर्यं महदद्भुतम् सप्तताल प्रमाणं तत् व्याप्तमूर्ध्वं समन्ततः तेजोमुषं च सर्वेषां महाश्रमविवर्जितम्
सर्वव्यापी सर्वबीजं चक्षुरोधकरं परम् दृष्ट्वा तेजस्वरूपं च ते देवाध्यान तत्पराः प्रणेमोपरया भक्त्या भक्ति नम्रात्मकन्धराः परमानन्द संयोगात् अश्रुपूर्णा विलोचनाः पुलकाङ्कित सर्वाङ्गा आञ्चा पूर्ण मनोरथाः नत्वा तेजस्वरूपं च तमीशं त्रिदशेश्वराः तत्रोत्थाय ध्यानयुक्ताः प्रतस्तोस्तेजसः पुरः ध्यात्वैवं जगतां धाता बभूव सम्पुटाञ्जलिः दक्षिणे शङ्करं कृत्वा वामे धर्मं च नारद भक्त्युद्रेकात् प्रतुष्टावध्यानैकतानमानसः परात्परं गुणातीतं परमात्मानमीश्वरं ब्रह्मोवाच परं वरेण्यं वरदं वरदानां च कारणं कारणं सर्वभूतानां तेजोरूपं नमाम्यहं मङ्गलं मङ्गलानां च मङ्गलं मङ्गलप्रदम् समस्तमङ्गलाधारं तेजोरूपं नमाम्यहं स्थितं सर्वत्र निर्लिप्तमात्मरूपं परात्परम् निरेहमवेतर्क्यं च तेजोरूपं नमाम्यहं सगुणं निर्गुणं ब्रह्म ज्योतिरूपं सनातनम् साकारं च निराकारं तेजोरूपं नमाम्यहं समनिर्वचनीयं च व्यक्तमव्यक्तमेककं स्वेच्छामयं सर्वरूपं तेजोरूपं नमाम्यहं गुणत्रय विभागाय रूपत्रय धरं परम् कलया ते कृता सर्वे किं जानन्ति श्रुते परम् सर्वाधारं सर्वरूपं सर्वबीजमभिजकम् सर्वान्तकमनन्तं च तेजोरूपं नमाम्यहम् लक्ष्यं षड्गुणरूपं च वर्णनीयं विचक्षणैः किं वर्णयामि लक्ष्यं च तेजोरूपं नमाम्यहम् अशरीरं विग्रहवदिन्द्रियं यदतीन्द्रियम् अशरीरं विग्रहवत् इन्द्रियं यदत् इन्द्रियं यदस्साक्षी सर्वसाक्षी तेजोरूपं नमाम्यहं गमनार्हमपादं यत् अचक्षुः सर्वदर्शनं हस्तास्यहीनं यद्भोक्तृ तेजोरूपम् नमाम्यहं वेदे निरूपितं वस्तु सन्तशक्ताश्च वर्णितुम् वेदे निरूपितं यत्तत्तेजोरूपं नमाम्यहं सर्वेशं यदनीशं यत् सर्वादि यदनादि यत् सर्वात्मकमनात्मं यत् तेजोरूपं नमाम्यहम् अहं विधाता जगतो वेदानां जनकः स्वयं
पाता धर्मो हरे हर्ता स्तोतम शक्ता न के पियत सेवया तव धर्मोयम् पालने च निरूपितः तवाज्ञया च संहर्ता त्वया काले निरूपिते निःशेषोत्पत्ते कर्ताहं त्वत्पादाम्भोज सेवया कर्मिणां फलदाता च त्वं भक्तानां च न प्रभुः ब्रह्मांडे बिंबसदृशे भूत्वा विषयिनो वयम् एवं कतिभिधा सन्ति तेष्वनन्तेषु सेवकाः यथा न संख्या रेणूनां तथा तेषामणीयसाम् सर्वेषां जनकश्चेषो यस्तं स्तोतुं च के क्षमाः एकैकलोमविवरे ब्रह्माण्डमेकमेककं यस्यैव महतो विष्णोः षोडशांशस्तवैवसः ध्यायन्ते योगिनः सर्वे तवैतद्रूपमीप्सितम् त्वद्भक्तदास्य निरताः सेवन्ते चरणाम्बुजम् किशोरं सुन्दरतरं यक्षं कमनीयकम् मन्त्रध्यानानुरूपं च दर्शयास्माकमीश्वर नवीनजलदश्याम पीताम्बरधरम्बरम् द्विभुजं मुरलीहस्तं सस्मितं सुमनोहरम् मयूरपि च चूडं च मालते जालमण्डितं चन्दनागुरुकस्तूरे कुङ्कुमद्रवचर्चितम् अमूल्यरत्नसराणां सारभूषणभूषितम् अमूल्यरत्नरचित किरीट मुकुटोज्ज्वलम् शरत् प्रफुल्ल पद्मानां प्रभामोष्यास्य चन्द्रकम् पक्वबिम्ब समानेन शधरोष्टेन राजितम् पक्वदाढिमबीजाभात् दन्तपङ्क्ति मनोहरम् केलिकदम्बमूले च स्थितं रास रसोन्मुखम् गोपेवत्र स्मिततनुं राधावक्षस्थलस्थितम् एवं वाञ्छितरूपं ते द्रष्टुं को वा न चोत्सुकः इत्येवमुक्त्वा विश्वसृट् प्रणनामः पुनः पुनः एवं स्तोत्रेण तुष्टाव धर्मोऽपि शङ्कर स्वयं न नाम भूयो भूयश्च साश्रुपूर्णविलोचनः तिष्ठातोऽपि पुनः स्तोत्रं प्रचक्रोस् त्रिदशेश्वराः व्याप्तास्तत्र श्रमे सर्वे श्रीकृष्णतेजसा मुने तव राजमिमं नित्यं ब्रह्मेश धर्मभिकृतम् पूजाकाले हरेरेवं भक्तियुक्तश्च य पठेत् सुदुर्लभां दृढां भक्तिं निश्चलां लभते हरे सुरासुर मुनीन्द्राणां दुर्लभं दास्यमेव च हणिमादिक सिद्धिं च सालोक्यादि चतुष्टयम् इहैव विष्णो तुल्यश्च विख्यात पूजितो ध्रुवम् वाक्सिद्धिर्
मंत्र सिद्धिश्च भवेत् तस्य सुनिश्चितम् सर्वसौभाग्य संयुक्तम् यशसा पूरितम् जगत् पुत्रश्च विद्या कविता निश्चला कमाला तथा पत्नी पतिव्रता साध्वी सुशीला सुस्थिरा प्रजाः कीर्तिश्च चिरकालीना त्वन्ते कृष्णान्तिके गतिः। इति श्री ब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे गोलोकवर्णने श्रीकृष्णस्तोत्रराजपठनं नाम पंचमाध्यायः।